ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ಲೋಕಾಧ್ಯಯನಂ ಇತ್ಯಸ್ಯಾಂ ಮಾಲಿಕಾಯಾಂ ಅಯಂಚ ಅದ್ಯತನಃ ಶ್ಲೋಕಃ ಅತ್ರ ವಿದ್ಯತೆ ಯುಷ್ಮಾಕಂ ಪುರತಃ. ದೀರ್ಘಮಾಯುಃ ಸದಾರೋಗ್ಯಂ ಕೋಶವೃದ್ಧಿರ್ಬಲೋನ್ನತಿಃ ಮಮಾಸ್ತು ನಿತ್ಯಮಾನಂದಃ ಪ್ರಸಾದಾತ್ ತವ ಶಂಕರ. ಏತಸ್ಯ ಶ್ಲೋಕಸ್ಯ ಪದಚ್ಛೇದಃ ಏವಂ ಭವೇತ್. ದೀರ್ಘಂ ಆಯುಃ ಸದಾ ಆರೋಗ್ಯಂ ಕೋಶವೃದ್ಧಿಃ ಬಲೋನ್ನತಿಃ ಬಲ ಉನ್ನತಿಃ ಇತಿ ಸಂಧಿವಿಚ್ಛೇದಃ. ಮಮ ಅಸ್ತು ನಿತ್ಯಂ ಆನಂದಃ ಪ್ರಸಾದಾತ್ ತವ ಶಂಕರ. ಇದಾನಿಂ ಏತಸ್ಯ ಅನ್ವಯಂ ಜಾनीमः. ದೀರ್ಘಂ ಆಯುಃ ಸದಾ ಆರೋಗ್ಯಂ ಕೋಶವೃದ್ಧಿಃ ಬಲೋನ್ನತಿಃ ಆನಂದಃ ಶಂಕರ ತವ ಪ್ರಸಾದಾತ್ ಮಮ ನಿತ್ಯಂ ಅಸ್ತು. ಹೇ ಶಂಕರ, ತವ ಪ್ರಸಾದಾತ್ ಏತತ್ ಸರ್ವಂ ಮಮ ಭವತು ಇತಿ ಅತ್ರ ಕಾಚಿತ್ ಪ್ರಾರ್ಥನಾ ವಿದ್ಯತೆ. एवं अर्थं वयं जानीमः. सामान्यः सरलः अर्थः सुलभः अर्थः अत्र विद्यते. हे शंकर, तव प्रसादात् तव अनुग्रहात् मम मे नित्यं सदा एवं भवेत्. किं किं भवेत् अत्र विद्यते. दीर्घम् आयुः, आयुः दीर्घकालपर्यन्तं भवेत्. मम आयुष्यं दीर्घं भवेत् येन अहम् अधिकसमयं भवतः ध्यानं कर्तुं प्रयत्नं कुर्यां. तथा मम आयुः दीर्घं भवेत्, दीर्घकालपर्यन्तं भवतः पूजां सेवां कर्तुं यथा अहं शक्नुयां तथा करोतु. पुनश्च आरोग्यं स्वास्थ्यं भवेत्. सदापि मम स्वास्थ्यं भवेत्. आरोग्यमेव भाग्यं. यदि आरोग्यं सम्यक् नास्ति, मानसिकम् आरोग्यं दैहिकम् आरोग्यम् आधिः व्याधिः इति उभयमपि भवेत्. मम सदापि आरोग्यं भवेत्. पुनश्च येन अहम् आतिथ्यं कुर्यां कर्तुं शक्नुयां तथा मम कोशवृद्धिः सम्पद्वृद्धिः भवेत्. न केवलं सम्पदः वृद्धिः किन्तु मम वचनस्य वृद्धिः अपि भवेत्. कोशः इत्युक्ते धनस्य कोशः अपि भवेत्. मम वाक्चातुर्यस्य ज्ञानस्य कोशस्य अपि वृद्धिः वर्धनं भवेत्. तथैव बलोन्नतिः. यथा अहं सर्वमपि कार्यं कर्तुं शक्नुयां, भवतः सेवां कर्तुं, तव सेवां कर्तुं, दैवकार्यं देवकार्यं कर्तुम् अहं शक्नुयां तथा मम शक्तिः भवेत्, बलं भवेत्. पुनश्च आनन्दः हर्षः सदापि भवेत् मम, येन आनन्दः भूत्वा अहं तव सेवां कर्तुं शक्नुयां तथा आनन्दः अपि मम भवेत्. अतः हे शंकर, हे शंभो, हे परशिव, हे महादेव, तव अनुग्रहात् मम एतत् सर्वं भवेत् इति एका काचित् प्रार्थना अत्र विद्यते. अयं श्लोकः अनुष्टुप् छन्दसि वर्तते. श्लोकं गायाम. दीर्घमायुः सदारोग्यं कोशवृद्धिर्बलोन्नतिः ममास्तु नित्यमानन्दः प्रसादात् तव शंकर. एतस्य श्लोकस्य अभ्यासं कुर्वन्तु. अन्यमेकं श्लोकं स्वीकृत्य पुनः आगमिष्यामि. तावत्पर्यन्तं शुभमस्तु. धन्यवादः.